சரி, எல்லாருக்கும் 11 to 20 வந்துருச்சா? சரி, அப்போ 21 to 40 சொல்லுங்க. அச்சுத் எஸ்டி ஃபர்ஸ்ட்டு, ஹரிணி செகண்டு, அதுக்கப்புறம் ஸ்ரீஹரன், ஸ்ரீஹரி, ஸ்ரீசரன். சரியா? நாலு பேர் சொல்லுங்க, அதுக்கப்புறம் திருவ சொல்லுங்க. அடியேன் 11 to 20 மனப்பாடம் ஆயிடுச்சு எனக்கு ஸ்பீச். அடியே? அடியேன் 11 to 20 அடியனுக்கு மனப்பாடம் ஆயிடுச்சு சுவாமி, ஸ்ரீச்சரன். ஓகே, 1 to 10? அதுவும் மனப்பாடம் ஆயிடுச்சு அடியேன். ஓகே, 1 to 20 யாருக்காவது இன்னும் ஃப்ளூயண்டா வராம இருக்கா சொல்லுங்க. சைலண்டா இருந்தேன்னா I assume everybody is comfortable with 1 to 20. So அதனால we will do full ஸ்லோகம் 21 to 40. இல்லை, யாருக்காவது வரலன்னா நீங்க வந்து எப்படியும் சொல்லுங்க, தனியா ஒரு ரூம்ல சந்தை எடுக்கலாம். இப்போ வந்து அனந்தஸ்ரீ வந்து நீங்க 21லேருந்து ஆரம்பிங்கோ, இந்த நாலு பேர். அச்சுத், ஹரிணி, ஸ்ரீஹரி, ஸ்ரீசரன். அடியேன் अडियन् यौवराज्येन संयोक्तुमैच्छत् प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकयी। यौवराज्येन संयोक्तुम् ऐच्छत् प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकयी। यौवराज्येन संयोक्तुम् ऐच्छत् प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकयी। पूर्वं दत्तवरा देवी वरमेन मया च विवासनं च रामस्य भरतस्याभिषेचनम्। पूर्वं दत्तवरा देवी वरमेन मया च विवासनं च रामस्य भरतस्याभिषेचनम्। पूर्वं दत्तवरा देवी वरमेन मया च विवासनं च रामस्य भरतस्याभिषेचनम्। ससत्यवचनाद्राजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथः प्रियम्। सत्यवचनाद्राजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथप्रियम्। सत्यवचनाद्राजा धर्मपाशेन संयुतः विवासयामास सुतं रामं दशरथप्रियम्। स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात्। स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात्। स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात्। संव्रजन्तं प्रियो भ्राता लक्ष्मणो न जगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः। संव्रजन्तं प्रियो भ्राता लक्ष्मणो न जगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः। संव्रजन्तं प्रियो भ्राता लक्ष्मणो न जगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः। भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता। भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता। सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता। जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमावधूः। जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमावधूः। जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः। सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च। सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च। सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च। शृङ्गवेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियम्। शृङ्गवेरपुरे सूतं गङ्गाकूले கேக்குதா? கேட்கல. நாய்ஸ் கேட்கல. அடின் இப்ப கேக்குறதா? கேக்குறது. शृङ्गिपेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियम्। शृङ्गवेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियम्। गुहेन सहितो रामो लक्ष्मणेन च सीतया तेवनेन वनं गत्वा नदीस्तीत्वा बहुदकाः। गुहेन सहितो रामः लक्ष्मणेन च सीतया तेवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः। गुहेन सहितो रामः लक्ष्मणेन च सीतया तेवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः। चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथं कृत्वा रममाणावनेत्रयः। चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथं कृत्वा रममाणावनेत्रयः। चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथं कृत्वा रममाणावनेत्रयः। देवगन्धर्वसङ्काशात् तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तथा। देवगन्धर्वसङ्काशा तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तथा। देवगन्धर्वसङ्काशा तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तथा। சேர்த்து சொல்றச்சு தேவகந்தர்வசங்காஷாஸ்தத்ரதேன்னு சொல்லணும். சேர்த்து சொல்லுமா? அடியன் அங்க தேவகந்தர்வ சங்காஷால ஃபுல் லைனை சேர்த்து சொல்லணும்னா தேவகந்தர்வ சங்காஷாஸ்தத்ரதேன்னு சொல்லணும். ஓகே. देवगन्धर्वशङ्काशास्तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तदा। देवगन्धर्वसङ्काशास्तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तदा। पुत्रशोकातुरस्तथा। पुत्रशोकातुरस्तथा। राजा दशरथः स्वर्गं जगाम विलपन् सुतं मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः। राजा दशरथः स्वर्गं जगाम विलपन् सुतं गते तु तस्मिन् भरतः वसिष्ठप्रमुखैर्द्विजैः। राजा दशरथः स्वर्गं जगाम विलपन् सुतं गते तु तस्मिन् भरतः वसिष्ठप्रमुखैर्द्विजैः। नियुज्यमानो राज्याय नैच्छद्राज्यं महाबलः सजगामवनं वीरः। रामपादप्रसादकः। नियुज्यमानो राज्याय नैच्छद्राज्यं महाबलः स जगामवनं वीरः रामपादप्रसादकः। नियुज्यमानो राज्याय नैच्छद्राज्यं महाबलः स जगामवनं वीरः रामपादप्रसादकः। गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचद्भ्रातरं रामम् आर्यभावपुरस्कृतः। गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचद्भ्रातरं रामम् आर्यभावपुरस्कृतः। गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचद्भ्रातरं रामम् आर्यभावपुरस्कृतः। धन्यस्मि। मेव राजा धर्मज्ञ इति रामं वचोऽब्रवीत् रामोऽपि परमोदारः सुमुखस्तु महायशाः। त्वमेव राजा धर्मज्ञ इति रामं वचोऽब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहाशयाः। त्वमेव राजा धर्मज्ञ इति रामं वचोऽब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहाशयाः। रामोऽपि परमोदारः सुमुखः सुमहायशाः। रामोऽपि परमोदारः सुमुखः सुमहाशयाः। रामोऽपि परमो so महायशाः अडियन् महाशयाः अडियन् क्षम्यताम्। रामोऽपि परमोदारः सुमुखः सुमहायशाः। न चैच्छत्पितुरादेशाद्राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः। न चैच्छत्पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः। न चैच्छत्पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः। निवर्तयामास ततः भरतं भरताग्रजः सकाममनवाप्यैव रामपादावुपस्पृशन्। निवर्तयामास ततो भरतं भरताग्रजः सकाममनवाप्यैव रामपादावुपस्पृशन्। रामपादावुपस्पृशन्। निवर्तयामास ततो भरतं भरताग्रजः सकाममनवाप्यैव रामपादावुपस्पृशन्। नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः। नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः। नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः। रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः। रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः। रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः। धन्यस्मि। धन्यस्मि। 15 times. समः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षः लक्ष्मीवान् शुभलक्ष्मणः। समः समविभक्ताङ्गः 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 स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षः लक्ष्मीवान् शुभलक्ष्मणः। धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिवर्ष्यः समाधिमान्। धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिवर्ष्यः समाधिमान्। धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः। यशस्वी ज्ञानसम्पन्नः रुचिर्वश्यः समाधिमान् धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः। यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः। यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् प्रजापतिसमश्रीमान् धाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता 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 रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुरदीनात्मा विचक्षणः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुरदीनात्मा विचक्षणः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुरदीनात्मा विचक्षणः। धन्यवादः। सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्य सर्वसमश्चैव सदैव प्रियदर्शनः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्य सर्वसमश्चैव सदैव प्रियदर्शनः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्य सर्वसमश्चैव सदैव प्रियदर्शनः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्य सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रेव गाम्भीर्ये धैर्येण हिमवानिव स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रेव गाम्भीर्ये धैर्येण हिमवानिव स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव स सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशक्रोधे क्षमया पृथिवी समः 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 धनदेन समस्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं धनदेन समस्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं धनदेन समस्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं धनदेन समस्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं धनदेन समस्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथस्तुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया। ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां प्रकृतिप्रियकाम्यया। ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया। ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया। ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रिय ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया। ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।